अंबुजाय नमः ओम नारसिंहाय नमः ओम अच्युताय नमः ओम जनार्दनाय नमः ओम उपेन्द्राय नमः ओम हरये नमः ओम श्रीकृष्णाय नमः ओम श्रीकृष्णपरब्रह्मणे नमो नमः ओम उत्तिष्ठन्तु भूतपिशाचाः एते भूमिभारकाः एतेषां विरोधेन ब्रह्मकर्मसमारभेत् ओम सुमुखश्चैकदन्तश्च कपिलो गणकर्णिकः अम्बोऽग्निश्च विघ्नराजो गणाधिपः ध्रुवकेतुर्गणाध्यक्षः फालचन्द्रो विदाननः वक्रतुण्डश्शूर्पकर्णो हेरम्बस्कन्धपूर्वजः षोडशैतानि नामानि यः प्रदेच्छुनयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते श्रीमहागणाधिपते नमः।